यस्याभवद्भक्तजनार्ति हन्तुः पितृत्वमन्येषु अविचार्यतूर्णम् स्तम्भे अवतारः तमनन्यलभ्यम् लक्ष्मीनृसिंहम् शरणम् प्रपद्ये. श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्ताम् सदा हृदि. विश्वस्य मानरमहिं जन कामधेनुम् विश्वम्बराम शरणम् प्रपद्ये. सङ्कल्पकल्पलतिकामवधिं च मायाः स्वेच्छापराहमहिषीं सुलभानुकम्पाम् विश्वस्य मानरमहिं जन कामधेनुम् विश्वम्बराम शरणम् प्रपद्ये. काम्या हृदि प्रणव प्रियं ते संवेदयस्य किल मन्त्रगणस्तमेव इत्थं प्रतीतमि भवामि हरेश्विनानि सोतुं यथावदवनेक इवाहृदि त्वाम् नित्यं हिराहितविपर्ययवर्तभावे त्वद्वीक्षणैकविनिवर्त्य बहुव्यमाये मुग्धाक्षरैक किल धारिणि मोदमाना मातस्तनन्दयनियं महिवर्तयेता. सङ्कल्पकिङ्कर चराचर चक्रवाणम् सर्वादिशायिनमनन्त शरस्य पुंसः भूमानमात्मविग वै पुनरुद्धयन्ति वाचामभूमिरपि भूमिरसि त्वमेव वेदस्तृणावधि विहार भविच्छतं ते विश्वं चराचरतया व्यतिदीर्यमानम् अम्बत्वदाश्रितया परिघोषयन्ति विश्वम्बरस्य दयितासि तथेक नाम सर्वं सहेत्यवनिदिव्य शतेति मातः विश्वं परेति विपुलेति वसुन्धरेति अन्यानिशान्यविमुहान्यविधानवृत्या नामान्यमूनि कथयन्ति तवानुभावम् तापान् शिवन्त सविता सुमनोगणानाम् रक्षाय शीतलकल प्रतिशम् फलानि प्रत्सङ्गमानवतिमानविरद्रघोषः शाकाशरैरधिगतो हरिसन्दनोऽसौ स्वेरेण वर्धितरसस्य मुखेन्दुना ते निष्पन्दताम् युजहतो निजया प्रकृत्या विश्रान्तिभूमिरसितत्पतरङ्गमन्ते एवेव विष्णुजलतेन पुनर्भवन्ति स्वाभाविकेव सुमनि श्रुतिभिर्दिभागे मर्त्युर्महिम्नि भवति प्रतिपन्नवासा शङ्के विमानभवन प्रतिमासमाना सम्वेरमप्रकृतयो विवहन्ति सद्वाः सम्भावयन्मधुरिपो प्रणयानुरोधा वक्षस्थलेन वरुणालय राजकन्या विश्वम्भरे बहुमुख प्रतिपन्नभोगः शेषात्मनानुभवतीं शिरसा ददाति क्रीडावराहदयिते कृतिनक्षतीन्द्राः दिशामहीशाः आमोदयन्ति भुवनान्यलिकाशिरानाम् अम्बत्पदम्भिरजसाम् परिणामभेदैः भूतेषु यत्पदविमानविशेषपात्रम् कोशम् तदेव पदवीनि विभावयन्तः भूतम् प्रभूतगुणपञ्जरमान्यमेतत् प्रायो निदर्शनतया प्रतिपादयन्ति कान्तस्वैष करुणा जगति प्रजानाम् आज्ञानिलङ्घनवशादुपजातरोषः अन्याय विश्वजननी क्षमया भवत्या सर्वावगाहनसभामुभयस्याम् आश्वासनाय जगताम् पुरुषे परस्मिन् आपन्नरक्षणदशामभिनेयकामे अन्तर्निते ते पयसि मज्जनमज्जनैषी पूर्वम् पराः बहुषा पुरुषोत्तमेन प्रीतेन भोगि सकले समुदीक्षुताय आदाहता प्रलयवारिदयस्तवासन् उद्वासमङ्गलविधे रुचिता मृदङ्गा व्योमादिरङ्गिन विभो प्रलयाम्बुराशौ देशं स्तरेष
ಸ್ಫುರಿತಾಂಗೈಃ ಅಂಗೈ ಹೃಯಸ್ತವದೇ ಪರಿರಂಭಲೀಲಾಂ ಸಾತೇ ವಯೋಧಿಯರ ಕೇಳಿ ಸಮುದ್ಧಿದಾಯ ಸೈರಂಧಿಗೇವ ವಿದದೆ ನವಮಂಗಲಾಗಂ ಅನ್ಯೋನ್ಯ ಸಂವರ ಜೃಂಭಿತ ತೂರ್ಯ ಘೋಷೈಃ ಸಂವರ್ಧ ಸಿಂಧು ಸಲಿಲೈರ್ವಿದಾಭಿಷೇಕ ಏಕಾದ ಪತ್ರಯ ಶಿರಿಷ್ವಮಿದಂ ಗುಣೈಸ್ವೈ ಅಧ್ಯಾಸ್ಯ ಭರ್ತುರತಿಗೋನ್ನತ ಮಂಸಪೀಠಂ ವಾಚುಸ್ತಮಾನ ರುಚಿರೇ ಭುಜ ಮಧ್ಯ ಭಾಗೇ ಪರ್ಯಾಯ ಮೌಕ್ತಿ ಕವತಿ ಮೃಷಶೈಲ್ಮಯೋಧೇ ಸರ್ವಾಣಿ ಸರ್ವಂ ಸಹ ಅಸ್ಯೇಷಾ ನಾರಾಯಣ
కవితార్కిక సింహాయ కళ్యాణ గుణశాలినే శ్రీమతే వెంకటేశాయ వేదాంత గురవే నమః.